नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा। छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। नमो वः सर्वेभ्यः उपस्थितेभ्यः। जयतु संस्कृतम् इति संस्थया समायोजितः एषः कार्यक्रमः। संस्कृत प्रशिक्षणम् इति अस्माभिः श्रूयते 15 दिनात्मकम् इति। अत्र ये केपि अहमहमिकया उपस्थिताः सन्ति, याश्च उपस्थिताः सन्ति, तेभ्यः ताभ्यश्च मम नमोवाकम् अहम् अर्पयामि। अथ च ये अस्मिन् कार्यक्रमे अस्माकं निमन्त्रणया आमन्त्रणया समागताः सन्ति, तेभ्यश्च मम नमो वचांसि। अद्य अस्मिन् कार्यक्रमे जयतु संस्कृतं द्वारा आयोजिते अस्मिन् संस्कृत प्रशिक्षणे अध्यक्षत्वेन अहम् सभायाः अध्यक्षत्वं ग्रहीतुम् अनुरुणध्मि। समाजसेविनः सन्ति एते लालकिशोर साह महोदयाः। एते जनकपुर धाम उपमहानगरपालिकायाः नगर प्रमुखाः सन्ति। अद्यत्वे मेयर इति कथ्यते। हामीकः जनकपुरबाट उपमहानगरपालिकाका नगर प्रमुख हुनुहुन्छ। एते अध्यक्ष रूपेण अद्य कार्यक्रमे आसन ग्रहणं कुर्वन्तु इति अहम् अनुरुणध्मि। अथ च अस्मिन् कार्यक्रमे अद्य प्रधानः अभ्यागतः प्रमुखः अभ्यागतः इति अस्माभिरुच्यते। प्रमुखातिथ्यग्रहणाय प्राध्यापकाः जगन्नाथ शर्म कंडेल महाभागाः सन्ति। स्वामी जगन्नाथाचार्याः इति उच्यन्ते। एते महोदयाः संपूर्णानंद संस्कृत विश्वविद्यालयस्य विभाग प्रमुखचराः सन्ति। सम्प्रति एते स्वामी जगन्नाथाचार्याः लक्ष्मीनारायण मन्दिरस्य मठाधीशाः सन्ति। लक्ष्मीनारायण मन्दिरं भरतपुर महानगरे वर्तते, लंकु नामक क्षेत्रे। अथ च प्रमुख प्रशिक्षकत्वेन आसनग्रहणाय मया अनुरुध्यन्ते पर्वतराज महोदयाः आचार्याः सन्ति। एते महेश संस्कृत गुरुकुलस्य अध्यापकाः अपि सन्ति। अथ च संस्कृतमयः नेपालः इत्यत्र स्वकीयं योगदानं कुर्वन्तः सन्ति। एवं समीक्षकरूपेण महेश संस्कृत गुरुकुलस्य प्राचार्याः सहप्राध्यापकाः सन्ति। एते नेपाल संस्कृत विश्वविद्यालयस्य आचार्याः विद्यावारिध्युपाधियुक्ताः गुरुप्रसाद सुवेदी महाभागाः आसनग्रहणाय अनुरुध्यन्ते। एवं च जयतु संस्कृतम् इति संस्थायाः महासचिव पदे रताः सन्ति प्राध्यापकाः नवराज कट्टेल महोदयाः। विद्यावारिध्युपाधियुक्ताः एतेपि सन्ति। अथ च मुकुंद लामिछाने महोदयाः सन्ति। एते सहप्राध्यापकाः सन्ति नेपाल संस्कृत विश्वविद्यालयस्य। विद्यावारिध्युपाधियुक्ताः सन्ति एते। अथ च जयतु संस्कृतम् इति संस्थायाः कोषाध्यक्षपदे सन्ति। एवं अहं विशेषतः अद्य ये उपस्थिताः सन्ति पिप्पलमणि महाभागाः, एतेषां महद् योगदानमस्ति। एवं धनञ्जय भण्डारी महोदयाः सन्ति। एते अस्माकं गुरवः। एते महत् परिश्रमेण एतस्य कार्यक्रमस्य सञ्चालनं कुर्वन्तो दृश्यन्ते प्रतिदिनम्। एवं अद्य प्राविधिकरूपेण अनेके महाभागाः अत्र सन्ति। वसन्ताचार्य महोदयाः, एतेषां महद् योगदानमस्ति। जीवन पौडेल महाभागाः सन्ति। एतेषां साहाय्येन कार्यक्रमस्य सौन्दर्यम् एधमान दृश्यते। एवं मनोज खनाल महोदयाः सन्ति। एवं ज्ञाताः अज्ञाताः सर्वेपि सहयोगिनः मया प्रणम्यन्ते। अथ च विनिवेद्यन्ते आसनग्रहणाय। अहं नाधिकं वच्मि, समयः व्यपगतः न स्यात् इति धिया अहं
अद्य अद्यतनस्य कार्यक्रमस्य प्रमुख प्रशिक्षकं महोदयं प्रशिक्षणार्थम् अनुरुणद्मि। एते स्वस्य प्रस्तुतये अनुरुध्यन्ते मया। धन्यवादः। नमो नमः। नमो नमः। कृपया को होस्ट कुर्वन्तु। स्क्रीन शेयर इत्यस्य अनुमतिः नास्ति। सर्वेभ्यो नमः। अत्र समुपस्थितान् सर्वान् नौमि। मनोज भण्डारी महाभागः यान् नतवान् मनोज भण्डारी महाभागः यान् नतवान् तान् अहमपि नौमि। ते सर्वेपि मम पूजार्हाः, ते सर्वेपि मम नमस्कारार्हाः सन्ति। तेभ्यः सर्वेभ्यः नमः। उपस्थितेभ्यः छात्रबान्धवेभ्यः, उपस्थितेभ्यः संस्कृतानुरागिभ्यः, उपस्थितेभ्यः विद्वद्वरेभ्यः, उपस्थितेभ्यः अतिथिभ्यः सर्वेभ्यः मे नमः। मे नमांसि सन्तु। इतः परं संस्कृतप्रशिक्षणम् आरेभे, किन्तु मम अनुमतिर्नास्ति वा इति अस्ति। अधुना शोभनम्, अतीव शोभनम्। अहं स्क्रीन् शेयर कुर्वन् अस्मि। किञ्चित् क्षणं प्रतीक्षन्तु कृपया। क्षणमेकं प्रतीक्षन्तु। क्षणमेकं प्रतीक्षां कुर्वन्तु। प्रतीक्षन्तु इति न भवति चेत् प्रतीक्षां कुर्वन्तु। शोभनं। सर्वेभ्यो नमः। अधुना आरभ्यते मया। नमो नमः। नमो नमः। अद्य संस्कृतकक्षायाः पञ्चमदिवसः। पञ्चमे दिवसे अपि क्रियापदस्य एव अभ्यासः वर्तते। ह्यस्तनदिवसे अस्माभिः क्रियापदस्य अभ्यासो विहितः। क्रियापदानि पठितानि, क्रियापदानि पठितवन्तः वयम्। अतः परं वयं पुनः क्रियापदस्य अभ्यासं कुर्मः। आदौ सरस्वतीं प्रार्थयामः। तद्दिव्यमव्ययं धाम सारस्वतमुपास्महे, यत्प्रकाशात् प्रलीयन्ते मोहान्धतमसश्चटाः। इतः परम् आरभ्यते। प्रथमं तावत् आवृत्तिर्विधीयते। अस्माभिः प्रथमदिने दिवसे परिचयो विहितः, द्वितीयदिवसे षष्ठीविभक्तिः पठिता, तृतीयदिवसे द्वितीया विभक्ति, तृतीयदिवसे बहुवचनानि पठितानि, बहुवचनशब्दाः पठिताः। अतः ह्यस्तनदिवसे अस्माभिः चतुर्थदिवसे क्रियापदानि पठितानि। तावत् प्रथमम् अभ्यासं कुर्मः। स्य इति कुत्र प्रयुज्यते? रामस्य, श्यामस्य। अकारान्तशब्देषु षष्ठीविभक्तौ स्य इति प्रयुज्यते इति प्रथमं तावत् अस्माभिः षष्ठीविभक्तौ पठितमासीत्। रामस्य, श्यामस्य, पुस्तकस्य, पर्वतस्य, धनञ्जयस्य इत्यादिकं भवति। हजुर एनोटेट ऑफ गरिदिनु। एनोटेशन ऑफ गरिदिनु। धन्यवादः। अस्माभिः तत् पठितमासीत्। स्य इति कुत्र प्रयुज्यते इति, स्य इति कुत्र प्रयुज्यते इति अस्माभिः पठितमासीत्। स्य इति कुत्र प्रयुज्यते? स्य इति अकारान्तशब्देषु, पुल्लिङ्गशब्देषु प्रयुज्यते इति अस्माभिः पठितमासीत्। एनोटेशन ऑफ इति न भवत् तत्र। एनोटेशन ऑफ गर्न न। सेक्युरिटी मा जानु। डिसेबल पार्टिसिपेंट्स एनोटेशन इति ऑप्शन स्यात्। डिसेबल एनोटेशन अदर्स मया विहितम्। एनोटेशन लाई क्लिक गरिदिनु, राइट हटाइदिनु। जातं जातं। मया कृतं तत्, मया कृतं। शोभनम्। अधुना मया विहितम्। अधुना मया तद् विहितं। धन्यवादः। इतः परं याः इति कुत्र प्रयुज्यते? षष्ठ्यां विभक्तौ याः इति कुत्र प्रयुज्यते? षष्ठी विभक्तौ अस्माभिः पठितमासीत्। याः, रमायाः,
सीतायाः शारदायाः आकारान्त स्त्रीलिंग शब्देषु या इति प्रयुज्यते। अतः रमायाः पुत्रः, रमायाः पुत्रः, रमायाः पतिः विष्णुः, इंदिरायाः पतिः विष्णुः, सीतायाः पतिः रामः, गीतायाः उपदेष्टा कृष्णः, अंबिकायाः छात्रः, अंबिकायाः पुत्रः, शारदायाः भक्तः, अहं शारदायाः भक्तः इति भवति। ततः याः इत्यस्यैव प्रयोगः अन्यत्र अपि क्रियते, यथा नदी, भगवती, देवी इत्यादौ अपि याः भवति, किन्तु भगवती इत्यस्य इकारस्य तत्र लोपः प्रथमं तावत् भवति। भगवती इत्यस्य इकारं विस्थाप्य तत्र अस्माभिः याः इति योजनीयं। देव्याः, नद्याः, गौर्याः इति आवृत्तिः अस्माभिः तावत् एतावता विधीयते। म आवृत्ति सत्रलाई अलि छिटो छिटो गर्छु, आवृत्ति सत्रमा धेरै अल्झिन्न। यसरी हामीले गरेका थियौं। हजुरहरूलाई आवश्यक छ भने कृपया स्क्रिनशट कुर्वन्तु, तत्र ग्रहणं कुर्वन्तु। इतः परम् अन्यत्र गच्छामः। ह्यस्तनदिवसे अस्माभिः क्रियापदानि पठितानि। तत्र क्रियापदेषु अस्माभिः प्रथमं तावत् किं पठितं, बालकः किं करोति, बालिका किं करोति इत्यादि पठितं। बालकः गच्छति, बालकः गच्छति, बालकः गच्छति, बालिका गच्छति, पिता गच्छति, पुत्रः गच्छति, महिला गच्छति। अत्र किमपि भवितुम् अर्हति। बालकः बालिका यो ठाउँमा जे पनि हुन सक्छ, बालकः पुत्रः जे पनि हुन सक्छ, मात्र त्वं र अहं चाहिँ हुँदैन। त्वं र अहं बाहेक अरु जे पनि हुन सक्छ। भवान् गच्छति, खादति, खेलति, हसति इत्यादि भवति। बालकः गच्छति, बालिका गच्छति, बालकः खादति, बालिका खादति, बालकः खेलति, बालिका खेलति, छात्रः पठति, छात्रा पठति, शिष्यः लिखति, शिष्या लिखति, युवती आरोहति, युवकः आरोहति। एतावता पुल्लिङ्गे स्त्रीलिङ्गे यदि किमपि भवति। पिता पृच्छति, पुत्रः उत्तरति, पिता पृच्छति, पुत्रः उत्तरति, यत्किमपि भवितुम् अर्हति। अतः इतः परम् उत्तरयति इति लिखितं भवति। उत्तरयति इति समीचीनं स्यात्, उत्तरति इत्यतः। इतः परं किम् अस्ति? इतः परं बालकः बालिका इति, बालकः बालिका इति एकवचने, बहुवचने किं भवति? बालकः इति एकवचनं, बालकाः इति बहुवचनं, बालकाः बालिकाः, बालकाः गच्छन्ति। एता अत्र वामतः यानि क्रियापदानि, बायाँतिर जुन जुन क्रियापदहरू छन् तिनीहरूकै बहुवचन दाहिनेतर्फ छन्। वामतः यानि क्रियापदानि सन्ति तेषाम् एव बहुवचनानि दक्षिणतः सन्ति। गच्छन्ति, बालकाः गच्छन्ति, बालिकाः गच्छन्ति, बालकाः खेलन्ति, बालिकाः खेलन्ति, बालकाः पृच्छन्ति, बालिकाः पृच्छन्ति, पिता को ठाउँमा पितरः इति भवति। पितरः पृच्छन्ति, पुत्राः वदन्ति। बुबाहरू सोध्नुहुन्छ, छोराहरू उत्तर दिनुहुन्छ अथवा बोल्नुहुन्छ। पितरः पृच्छन्ति, पुत्राः वदन्ति। गुरवः पाठयन्ति, गुरवः पाठयन्ति, गुरवः पाठयन्ति, शिष्याः छात्राः पठन्ति। प्रशिक्षकाः संस्कृतं पाठयन्ति, प्रशिक्षार्थिनः संस्कृतं पठन्ति। संस्कृतं पठन्ति, हामी संस्कृत पढ्दैछौँ। प्रशिक्षकाः संस्कृतं पाठयन्ति, प्रशिक्षार्थिनः
संस्कृतं पठन्ति बालकाः बालिकाः आवृत्ति खण्ड भएको हुनाले म यसभन्दा अगाडि गएँ। अब यस पछाडि हामीले अरु के सिकेका छौं। अब यो बालक बालिकाको ठाउँमा हामीले जे पनि राख्न सक्छौं, तर त्यो तृतीय पुरुषको नेपाली व्याकरण जान्नु भएको छ भने तर व्याकरणमा नजाउँ। सह सा तत् पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग हामी जे पनि राख्न सक्छौं। सह लिखति सा लिखति। अब तत् पनि हुन्छ भने यदि लेख्छ कसै कुनै नपुंसक चीजले भने तत् लिखति। जस्तो हामी कहिलेकाहीँ कलमको प्रयोग गर्दाखेरि लेखनी भन्छौं, लेखनी लिखति भन्छौं। यो त स्त्रीलिङ्गमा भयो। तर यदि लेखनी कलमलाई जनाउने कुनै नपुंसकलिङ्गी लेखन यन्त्रम भनियो भने लेखन यन्त्रम लिखति, संगणक यन्त्रम लिखति। यस्तो प्रयोग गर्न सक्छौं, यसरी प्रयोग गर्न सक्छौं। त्यही भएर सह सा तत् पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग तीनटैमा लिखति हुन्छ। अब त्यसैगरी एसह एसा एतत् त्यसैमा पनि लिखति नै हुन्छ र भवान भवतीमा पनि लिखति नै हुन्छ। भनेको मतलब मैले आदरको सन्दर्भको कुरा गरेको थिएँ, सबैमा त्यही नै हुन्छ। लिखति चलति जस्तो सह चलति सा चलति तत् चलति जे पनि हुन सक्छ त्यसमा। एसह चलति एसा चलति जे पनि हुन सक्छ। भवान चलति भवती चलति जे पनि हुन सक्छ। हजुरहरूले त्यहाँ हेरेर शब्द आफूलाई प्रयोग गरेर मनलाग्दो राखेर वाक्य बनाउन सक्नुहुन्छ। वाक्यम निर्मापयितुं भवन्तः सक्षमाः सन्ति शक्नुवन्ति। इतः परं तस्यैव बहुवचने ते ताः तानि इति भवति। सः इत्यस्य ते भवति, सा इत्यस्य ताः भवति, तत् इत्यस्य तानि भवति। तत् लिखति तानि लिखन्ति, सः लिखति ते लिखन्ति, सा लिखति ताः लिखन्ति, तत् लिखति तानि लिखन्ति। अब अन्येषु अपि क्रियापदेषु तथैव प्रयोगं कुर्वन्तु। अरु क्रियापदहरुमा पनि त्यसै गरी प्रयोग गर्न हजुरहरूले सक्नुहुन्छ। मैले धेरै क्रियापदहरु यहाँ दिएको छु, सबैको म अहिले बताउँदिन। ते गच्छन्ति, ते चलन्ति, ताः चलन्ति, तानि हरन्ति, एते पश्यन्ति, एताः लिम्पन्ति, भवन्तः कुर्वन्ति, भवत्यः पृच्छन्ति, एतावता भवन्तः प्रयोगं कर्तुं सक्षमाः सन्ति शक्नुवन्ति। यसरी प्रयोग गर्न हजुरहरू सक्षम भइसक्नु भएको छ। हिजोसम्म हामीले यति पढेका छौं। अब चाहिँ हामी आजको पाठ सुरु गरौँ। मम गुरुं वन्दे। सर्वप्रथमं मम गुरुं वन्दे। गुरु महाराजः नमस्यते, नमस्क्रियते गुरु महाराजः। रामानंद गुरु महेशाश्रमस्य संस्थापकः अस्ति। हिजो हामीले के पढेका छौं? अस्ति, अस्ति सन्ति, अस्ति सन्ति, अस्ति सन्ति। अस्ति इति एकवचनं, सन्ति इति बहुवचनं। सः बालकः अस्ति, ते बालकाः सन्ति। सः छात्रः अस्ति, ते छात्राः सन्ति। सा शिष्यः अस्ति, ते गुरवः सन्ति इति अस्माभिः ह्यस्तनदिवसे पठितं। रामानंद गुरुः महेशाश्रमस्य संस्थापकः अस्ति। रामानंद गुरुः महेशाश्रमस्य संस्थापकः अस्ति। अहं रामानंद गुरोः शिष्यः अस्मि। अहम् इत्युच्यमाने किं भवति तत्र पश्यन्तु। अद्य वयम् एतावता पठामः। हिजोसम्म हामीले ते ती र तिनीहरू भन्न सिक्यौं, तर आज हामी म हामीहरू भन्न बढी सिक्छौं। म हामीहरूका लागि क्रियापद के प्रयोग गर्ने हामी त्यो सिक्छौं। त्यही भएर रामानंद गुरुः महेशाश्रमस्य संस्थापकः अस्ति, सः अस्ति। अहं रामानंद गुरोः शिष्यः अस्मि, अहम् अस्मि। एतत् मम चित्रम् अस्ति, बाल्यावस्थायाः चित्रम् अस्ति। एतत् मम चित्रम् अस्ति, अतः मया मम चित्रं तत्र स्थापितम् अस्ति। अहं रामानंद गुरोः शिष्यः अस्मि, अस्ति अस्मि, अस्ति अस्मि। सः अस्ति, अहम् अस्मि, अहम् अस्मि। म हूँ इति नेपाल्यां, मैं हूँ इति हिंदी भाषायां, I am इति आंग्ल भाषायां। अहम् अस्मि इति भवति, अस्ति अस्मि,
अस्ति अस्मि इति स्मरन्तु। इतः परम् अन्यस्यां गच्छामः। एषः शिक्षकः अस्ति। एषः कः अस्ति? एषः शिक्षकः अस्ति। अस्ति इत्यस्य किं भवति? अहं प्रशिक्षकः अस्मि। अद्य मम भूमिका प्रशिक्षकस्य अस्ति, अतः अहं संस्कृतभाषायाः प्रशिक्षकः अस्मि। अस्ति अस्मि, अस्ति अस्मि। एषा वदति अहं छात्रा अस्मि इति वदति। एषः वदति एषः शिक्षकः अस्ति, अहं छात्रा अस्मि। एषा वदति अहं छात्रा अस्मि। एषा बालिका किं वदति? अहं छात्रा अस्मि इति एषा बालिका वदति। अहं न वदामि छात्रा अस्मि, अहं तु छात्रः अस्मि, अहं तु प्रशिक्षकः अस्मि, अहं शिष्यः अस्मि, अहं शिक्षकः अस्मि, अहं युवकः अस्मि। एषा किं वदति? एषा वदति अहं छात्रा अस्मि, अहं शिष्या अस्मि, अहं युवती अस्मि, अहं शिक्षिका अस्मि इति वदति। अतः अस्माभिः ज्ञातव्यम् अस्ति अस्मि। पुरुषः वा स्यात् स्त्री वा स्यात् वदति अस्मि इति। पुरुषः वा स्यात् स्त्री वा स्यात् किं वदति? अस्मि इति वदति। अस्मि हूँ यसमा त नेपालीमा पनि भेद छैन। अस्मि इत्यत्र भेदः नास्ति। युष्मत् अस्मत् षट् संज्ञकाः त्रिषु स्वरूपाः इति। युष्मत् र अस्मत् शब्दको तिमी र ममा भेद छैन। यसको मतलब तिमी र ममा भेद छ होला, तर तिमी र ममा चाहिँ पुरुषले भने पनि तिमी, महिलाले भने पनि, महिलालाई भने पनि तिमी, पुरुषलाई भने पनि तिमी, महिलालाई भने पनि तिमी। पुरुषम अपि त्वम इति सम्बोध्यते, महिला अपि त्वम इति सम्बोध्यते। किन्तु अहम इति अपि पुरुषः अपि अहम वदति, महिला अपि अहम इति वदति। अतः अहम अस्मि, अहम अस्मि इत्यत्र भेदः नास्ति। भवन्तः तत् जानन्तु। धन्यवादः। इतः परं वयम् अन्यस्मिन् गच्छामः। किं भवति? अत्र सूचीं पश्यन्तु। सः एषः एषा भवान् भवति इति मया उपरि लिखितमपि आसीत्। सः एषः एषा भवति। स इत्यस्य क्रियापदस्य अन्ते किम् आगच्छति? सः एषः एषा भवान् भवति। सः अस्ति, अन्ते ति अथवा ति इति आगच्छति। ति अथवा ति इति आगच्छति। ती मात्रै भन्दा पनि त्यहाँ हुन्छ, तर त्यहाँ मैले ती लेखेको कारण चाहिँ के हो भने तीको चाहिँ उता मीमा अलिकति थोरै रूप परिवर्तन हुन्छ, त्यसका लागि मैले सजिलोको लागि लेखेको हुँ। सारल्यार्थम सरलतायै मया तत् लिखितम्। अस्ति इति भवति, ती अन्ते आगच्छति। अत्ति इति अस्ति, ति इति आगच्छति, किन्तु ति इत्येव अपि भवति। ति इति आगच्छति, अन्ते ति इति आगच्छति। करोति ति इति आगच्छति अन्ते। एति ति इति आगच्छति। छिनत्ति ति इति आगच्छति। जुहोति ति इति आगच्छति। सः अस्ति, एषः अत्ति, भवान् करोति, एषा एति, भवती छिनत्ति, याजकः जुहोति, गुरुः पाठयति, शिष्यः पठति, रामचन्द्रस्य पुत्रः लवः युध्यति। रामचन्द्रस्य पुत्रः लवः युध्यति। रामचन्द्रस्य पुत्रः लवः युध्यति। चुपल् पौडेल हस्तम् उत्थापयन्तः सन्ति, कृपया क्षणं प्रतीक्षां कुर्वन्तु। रामचन्द्रस्य पुत्रः कः? लवः। किं करोति? युध्यति। युध्यति इत्युक्ते युद्धकर्षन्। नमो नमः गुरुदेव। नमो नमः। नमो नमः। किं वक्तव्यं? जुहोति का अर्थ के हो गुरुजी? के को? जुहोति। जुहोति इत्यस्य अर्थः अस्ति हवनं करोति। जुहोति इत्यस्य अर्थः भवति हवनं करोति इति अर्थः भवति। कृपया तत् जानन्तु।
जुहोति हवनं करोति इति भवति। ति इति अन्ते आगच्छति, सः एषः एषा भवान् भवति इत्यत्र ति इति अन्ते आगच्छति। इतः परं पश्यन्तु, अहं किं करोमि, एषः जुहोति, अहं किं करोमि, अहम् अस्मि, एषः अस्ति, एषः छात्रः अस्ति, भवान् शिष्यः अस्ति, भवान् संस्कृतानुरागी अस्ति, अहं प्रशिक्षकः अस्मि। अस्ति अस्मि ति इत्यस्य स्थाने मि इति प्रयुज्यते। अहम् इत्युच्यमाने म भन्दाखेरि मि इति प्रयुज्यते। अहम् इत्युच्यमाने मि, सः इत्युच्यमाने ति, अहम् इत्युच्यमाने मि इति भवति। अहम् अस्मि, सः अस्ति, अहम् अस्मि, सा अस्ति, अहम् अस्मि, सा देवी अस्ति, अहं भक्तः अस्मि, सरस्वती माता अस्ति, अहं पुत्रः अस्मि, अस्मि इति भवति। ततः अत्ति इत्यस्य किं भवति, अत्ति इत्यस्य अदमि भवति। ति इति यत्र आगच्छति, अत्र पश्यन्तु, ति इति द्वित्व भएको त जोडिएको ति हुन्छ नि, ति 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 इति भन्दाखेरिको ति छ नि, त्यो तिको ठाउँमा चाहिँ दमि आउँछ, दमि, अदमि यस्तो हुन्छ। थोरै परिवर्तन हुने भएको हुनाले मैले लेखेको हुँ, त्यसको व्याकरणिक नियमतिर हामी जाँदैनौँ। अत्ति भन्दाखेरि अदमि हुन्छ, त्यो आत्मी हुँदैन, त्यो अतको त चाहिँ द भएर जान्छ उतापट्टि, त्यही भएर दमि बनाएको मैले उतापट्टि। अत्ति भनेको भोजनम करोति, अत्ति भनेको खान्छ भनेको है, फेरि अत्ति भनेको खान्छ भनेको, अदमि भनेको खान्छु, अहम फलम अदमि, सः फलम अत्ति, अहम फलम अदमि, कालः कालः अत्ति, कालले खान्छ, कालः अत्ति, कालः अत्ति, अहम अदमि, अहम अदमि एतावता भवति। करोति इत्यस्य किं भवति, ति इत्यस्य स्थाने मि इति संस्थाप्यते, करोमि, अहं करोमि इति वृथा अभिमानः इति अस्ति। अहं करोमि, सः करोति, अहं करोमि, सः करोति, अहं करोमि, सः एति, एति इति गच्छति, एति इत्यस्य अर्थः भवति गच्छति, एति इत्यस्य अर्थः भवति गच्छति, सः एति, अहम् एमि इति भवति। एति इत्यस्य अर्थः भवति गच्छति, एति भनेको जान्छ हो, अहम एमि। मैले यो तपाईहरुलाई यसो सिकाउनको लागि मैले फरक फरक प्रयोग गरेको छु। यति सरल सरल क्रियापदहरू पनि हामीले बिस्तारै पछाडी मैले त्यहाँ सूचीमा दिएको छु। अहिले एकछिनपछि धैर्य गर्नु होला। धैर्यं कुर्वन्तु कृपया। छिनद्मि, छिनत्ति, छिनत्ति, अत्ति इति ति यत्र आगच्छति तत्र द्मि इति भवति, मया उक्तमासीत्। छिनत्ति इति अत्ति इति आगतं, तत्र अस्माभिः किं लिखितं, छिनद्मि इति लिखितं, छिनद्मि इति लिखितं, द्मि इति लिखितं, छिनत्ति छिनद्मि। जुहोति, जुहोमि, जुहोमि एतावता भवति। जुहोमि इति हवनं करोमि, जुहोमि इति हवनं करोमि। छिनत्ति इति छिनत्ति छिनद्मि, जुहोति जुहोमि इति भवति। शोभनम्, अतीव शोभनम्। इतः परं नवीने गच्छामः, अन्ये गच्छामः। अस्माभिः किं पठितं, ति इत्यस्य मि इति भवति। ति मि, अस्ति अस्मि। ति द्मि, अत्ति अद्मि इति पठितं। जुहोति जुहोमि, करोति करोमि इति पठितं। सः करोति, अहं करोमि, सः सः गच्छति, तस्य किं भवति इति अस्माभिः पठ्यते पुनः। यदि ति इत्यस्य स्थाने मि तु भवति, किन्तु ति इत्यस्य स्थाने मि सर्वत्र तथा एव न भवति, किञ्चित् कुत्रचित् परिवर्तनं भवति। यथा एषा खेलति, अति इति अन्ते आगच्छति चेत्, अस्ति इत्यत्र अकारः ति इत्यत्र ति इत्यस्य पूर्वं नास्ति। ति भन्दा अगाडि अकार छैन, अस्ति छ सिधै। तर यहाँ खेलतिमा अति यस्तो छ, अन्तिममा अति यस्तो छ, अति इति अस्ति।
अहं खेलामि भवति, तत्र किं भवति, अहं खेलामि इति भवति, आमि इति भवति। यदि अन्ते अति इति आगच्छति, ति इत्यस्मात् पूर्वम् अकारः यदि आगच्छति तर्हि आमि इति भवति। अकारः आकारः भवति, ति इत्यस्य मि इति भवति। अकारस्य आकारः भवति, ति इत्यस्य मि इति भवति। यथा एषः एषा खेलति, एषा खेलति, अहं खेलामि। अहम इत्यस्य विकल्पः नास्ति। अहम को ठाउँमा खेलामी, अहम को अहम भन्दा अरु केही पनि त्यहाँ प्रयोग हुँदैन। खेलामी, गच्छामी, खादामी इत्यादौ केही पनि प्रयोग हुँदैन। यो एषा भनेको ठाउँमा युवती खेलति, पुत्रः खेलति, पुत्री खेलति, बालकः खेलति, बालिका खेलति, यत्किमपि स्थापयितुं शक्यते। यत्किमपि तत्र अस्माभिः विस्थापयितुं शक्यते, जे पनि हामीले रिप्लेस गर्न सक्छौं। किन्तु अहम इत्यत्र विस्थापनं नास्ति, अहम को ठाउँमा रिप्लेस छैन। त्यही भएर अहम खेलामि, एषा वदति, अहम न वदामि। अहम पाठयामि, अहम पाठयामि, अहम शिक्षयामि। किन्तु एषः किं वदति, एषः वदति अहम खेलामि इति वदति। एषः किं वदति, अहम खेलामि। एषः क्रिकेट खेलं खेलति, क्रिकेट इति उच्यते, क्रिकेट खेलं खेलति। एषा किं करोति, एषा गायति। एषा किं करोति, एषा गायति। एषा गायति, एषा किं करोति, अहम शृणोमि। शृणोति इति भवति, शृणोति। शृणोति इत्यस्य अर्थः भवति शुन्छ। तस्य बहुवचने शृणोन्ति न भवति, शृण्वन्ति इति भवति। मया तत् प्रशिक्षितं नास्ति, क्षम्यताम्। शृणोति, ओति यस्तो छ भने वन्ति यस्तो हुन्छ उतापट्टि। अन्ति भने जस्तो वन्ति हुन्छ, ओति छ भने चाहिँ वन्ति हुन्छ। त्यसलाई थोरै बिस्तारै पढ्दै जाँदाखेरि हजुरहरूले थाहा पाउनुहुन्छ। धेरै पढ्दै गर्नु होला। हामी नबुझेका कुराहरू सिक्दै पनि जानेकाहरूसँग सोध्दै पनि गर्दै गर्नु होला। तर यहाँ चाहिँ शृणोति छ नि, त्यसको शृणोमि हुन्छ। शृणोति इति सुन्छ, शृणोमि इति सुन्छु। शृणोति, शृणोमि इति भवति। अतः इतः परन्तु अति इति अन्ते आगच्छति चेत् किं भवति, अत्र मया लिखितमस्ति। अति इति अन्ते यदि आगच्छति तर्हि पठति, ति इत्यस्य अग्रे अ इति अस्ति। पठति यहाँ ति भन्दा अगाडि अकार छ। खादति यहाँ पनि ति भन्दा अगाडि अकार छ। पचति यहाँ पनि ति भन्दा अगाडि अकार छ। अति, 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 पठति, खादति, खेलति, गच्छति, हसति, वदति, पाठयति, शिक्षयति, प्रेरयति, उत्थापयति, उत्तिष्ठति इत्यादिकं बहूनि क्रियापदानि सन्ति। इत्यादिकानि बहूनि क्रियापदानि सन्ति, वर्तन्ते। किन्तु पठति, खादति, खेलति, अति इति अन्ते आगच्छति चेत् पठति, खादति, खेलति इत्यादिकं भवति। यः अस्माभिः पठितं तत्सर्वं। एषः पठति, एषा गच्छति, भवान् वदति, हिजो हामीले यसको पढिसकेका छौं। ह्यस्तन दिवसे अस्माभिः पठितम्। अहम् इत्यत्र किं भवति इति अस्माकम् अद्यतनस्य विषयः, अद्यतन दिवसस्य विषयः, अद्यतनः विषयः। अहम् यसको ठाउँमा के हुन्छ, अहम् यसको ठाउँमा चाहिँ के हुन्छ, आजको विषय चाहिँ यो हो। अहम् पठति, मया उक्तम् आमि, अति आमि इति भवति। अन्ते किं भवति, आमि भवति। पठति, पठामि। पठति, ति इत्यस्य स्थाने मि इति स्थापयन्तु, अ इत्यस्य आकारं कुर्वन्तु। मि, तिलाई मिले रिप्लेस गर्नुहोस्, अलाई आकार गर्नुहोस्। ति इत्यस्य स्थाने मि इति स्थापयन्तु, अ इत्यस्य आकारं कुर्वन्तु। पठति, पठामि। खादति इत्यस्य किं भवति, इतः परं हस्तम् उत्थापयन्तु कृपया। सहभागितां कुर्वन्तु, हात उठाउनु होला। एक जनाले एकदम छिटो उठाउनु होला, छिटो गर्नु होला है त। हात उठाउनु होला। सोम शर्मा स्थापितवान्, अनम्यूट करोतु कृपया। सोम शर्मा वदतु, खादति इत्यस्य किं भवति। अहम् एषः खादति, अहं किं करोमि, अहं खादामि। शोभनम्, शोभनम्। अपरः वदतु, कः अस्ति अपरः, सन्तोष सिंह वदतु।
अहं खादामि इति भवति अतीव शोभनम् अहं खादामि इति भवति अतीव शोभनम् इतः परं कः अस्ति पचति इत्यस्य किं भवति माता ओदनं पचति अहं पचामि पचामि अतीव शोभनं पचामि खेलामि इति लिखितमस्ति अत्र तत्र क्रमः विशृङ्खलितः जातः यहाँ खेलति इत्यस्य खेलामि भवति पचति इत्यस्य पचामि इति भवति शोभनम् अतीव शोभनं पश्यति इत्यस्य किं भवति अपरः पश्यामि पश्यामि प्रकाश गिमिरे मुगा अतीव शोभनं पश्यति इत्यस्य भवति पश्यामि अतीव शोभनं सः पश्यति अहं पश्यामि भित्रभित्रै बोल्दै गर्नु होला है सबैले भित्रभित्रै बोल्दै गर्नु होला गच्छति बालकः गच्छति अहं निश्चल आचार्य वदतु अहं बलराम कोजु वदतु तस्य संजाले समस्या अस्ति इति अहं मन्ये अपरः कः अस्ति बलराम कोजु कृपया वदतु निश्चल आचार्य वदतु पश्यति इत्यस्य किं भवति अहं पश्यामि शोभनम् अतीव शोभनं तर हजुरले अलिकति ध्यान सुन्नु होला अनम्युट गरेर बस्नु होला अतीव शोभनं धन्यवादः बलराम कोजु धन्यवादः सम्यक् शृण्वन्तु इतः परं किम् अस्ति अर्चति अहम अर्चामि इति भवति अतीव शोभनम् उपस्थिते धन्यवादः उपस्थितिको लागि धन्यवाद छ अब अर्कोमा जान्छौँ अब हामीले एक वचन चाहिँ लगभग सिकेका छौँ आजको लागि हामी 9 बजेसम्म मात्रै पढ्छौँ हामीले एक वचन लगभग सिकिसक्यौँ के हुन्छ तीको ठाउँमा मी हुन्छ तर त्यो ती भन्दा अगाडि अ चाहिँ आयो भने त्यो चाहिँ आ हुन्छ अरु आयो भने मी हुन्छ हैन अरु आयो भने जस्तो ओ आयो भने ए आयो भने अथवा अकार आएन भने अनि ती आयो भने चाहिँ त्यो अगाडिको त चाहिँ द हुन्छ आदमी हुन्छ छिनत्ती भन्दाखेरि छिनद्मी हुन्छ अत्ति भन्दाखेरि आदमी हुन्छ इति अस्माभिः पठितं किन्तु यदि अकारः आगच्छति ती इत्यस्य अग्रे इति अकारः आगच्छति ती भन्दा अगाडि अकार आयो भने अकारः आकारः भवति ती इति मी भवति बालकः अस्मि अहं बालकः अस्मि एषः किं वदति अहं बालकः अस्मि इति वदति हामीले एक वचन लगभग सिक्यौं अब बहुवचनतिर प्रवेश गरौँ है त थोरै नबुझेको कुरा अहिले अन्तिमतिर थोरै म 5 मिनेट दिन्छु आजको लागि चाहिँ बालकः अहं बालकः अस्मि इति वदति मया उपरि उक्तम् अहं शिष्या अस्मि इति एते किं वदन्ति वयं युवतयः स्मः इति वदन्ति एते किं वदन्ति वयं युवतयः स्मः एषः बालकः अहं बालकः अस्मि इति एषः वदति वयं युवतयः स्मः इति एते वदन्ति स्मः इति भवति अस्मि इत्यस्य बहुवचनं हु इत्यस्य छु इत्यस्य बहुवचने किं भवति हौ छौ इति भवति नेपाल्यां मैं हूँ इत्यस्य भवति हम हैं इति भवति किन्तु संस्कृते अस्मि इत्यस्य किं भवति स्मः भवति स्मः इति भवति अत्र यो अस्मिको चाहिँ स्म हुन्छ भन्ने चाहिँ सिक्नु पर्छ भनेर यसलाई विशेष रूपमै सिकाइएको हो अस्मि स्म यति चाहिँ विशेष सम्झिनु होला अहं बालकः अस्मि एते युवतयः सन्ति वयं युवतयः स्मः एते युवतयः इति भनेछु एताः युवतयः हुन्थ्यो मैले अशुद्ध उच्चारण गरेँ क्षमा एताः युवतयः सन्ति वयं युवतयः स्मः इति भवति किं भवति अहं बालकः अस्मि वयं युवतयः स्मः इति एताः वदन्ति किं वदन्ति एताः किं वदन्ति वयं युवतयः स्मः इति वदन्ति अन्यत्र गच्छन्तु अग्रे गच्छामः अस्मि स्मः अस्मि इत्यस्य बहुवचनं स्मः वयं भवति किं भवति अहम् इत्यस्य बहुवचने वयं भवति
अहम वयम अस्मि स्मः अहम अस्मि वयम स्मः अहम छात्रः अस्मि वयम छात्राः स्मः अहम शिक्षकः अस्मि वयम शिक्षकाः स्मः अहम विद्यार्थी अस्मि वयम विद्यार्थिनः स्मः अहम बालकः अस्मि वयम बालकाः स्मः इति भवति स्मः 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 अस्मि स्मः। अब यतापट्टि खेलामी खेलामी मी को ठाउँमा मह राखिदिनुहोस् बहुवचनमा सजिलो छ। अहम इत्यस्य मी इति भवति इति अस्माभिः उपरि पठितं माथि पढिसक्यौं हामीले अहम को ठाउँमा मी हुन्छ। अब उता वयम इत्यत्र मह इति भवति मह इति भवति। अहम खेलामी इति कः वदति एषः वदति यः खेलन् अस्ति एषः किं वदति अहम खेलामि इति वदति। एते एते एताः बालिकाः किं वदन्ति एते बालकाः किं वदन्ति वयं खेलामः इति वदन्ति। किं वदन्ति वयं खेलामः वयं अहं गच्छामि वयं गच्छामः अहम आमि आमः अथवा मी मह आमि आमः इति भवति। अस्ति अस्मि स्मः त्यो चाहिँ विशेष हो है त्यो चाहिँ रूप चाहिँ त्यस्तो रूप अस्मिको अस्मः नभएर स्मः मात्रै हुनु चाहिँ त्यो विशेष हो र त्यो सबैभन्दा बढी प्रयोग हुने क्रियापद हो। अंग्रेजीमा पनि बी भर्ब भनेर बढी प्रयोग गरिन्छ र नेपालीमा पनि हुँ छु आदि इत्यादिको बढी प्रयोग हुन्छ। त्यही भएर मैले त्यो स्मि स्मः के अरे अस्मि स्मः चाहिँ सिकाइहालेको हो। त्यो चाहिँ विशेष हो। अस्मि र स्मः चाहिँ अलि विशेष हो। त्यो बाहेक खेलामी खेलामः अब यसै अनुसार गर्न सक्नुहुन्छ। अहम पश्यामि इति एषः वदति अहम पश्यामि इति एषः वदति। एते किं वदन्ति वयं पश्यामः आमि आमः आमि इत्यस्य आमः इति भवति वयं पश्यामः इति भवति। अहम पश्यामि वयं पश्यामः अहम सूर्यं पश्यामि वयं सूर्यं पश्यामः। अहम पश्यामि वयं पश्यामः मात्रै भन्नु होला। एषः कः अस्ति युवकः किं वदति युवकः अहम पश्यामि इति वदति। एते किं वदन्ति एते वयं पश्यामः इति वदन्ति। अतः अहम पश्यामि वयं पश्यामः अहम खादामि वयं खादामः अहम खेलामि वयं खेलामः इति भवति। हात उठाउनु होला कृपया हस्तम उत्थापयन्तु। कः मधु अजित पांडे उत्थापितवान् ऋषिकेश रिजाल मधु अजित पांडे नमो नमः गुरुदेव। आमि वदामि वदामि इति भवति। वदति इत्यस्य किं भवति वदामि भवति। खेलति इत्यस्य किं भवति खेलामि खेलति इत्यस्य किं भवति खेलामि खेलति खेलामि। अतीव उपस्थितै धन्यवादः। खेलति इत्यस्य खेलामि भवति। गच्छति इत्यस्य किं भवति अपरः वदतु ऋषिकेश रिजाल वदतु। गच्छति इत्यस्य किं भवति गच्छामि गच्छति गच्छामि अतीव शोभनम्। हसति इत्यस्य किं भवति हसामि हसामि गुरु अतीव शोभनम्। अपरः वदतु कः वदति इंदिरा वदति इंदिरा वदतु। खादति इत्यस्य किं भवति खादति खादामि खादामि अतीव शोभनम्। सः पृच्छति अहं पृच्छामि सः पृच्छति अहं पृच्छामि। सोध्छु भनेको है म सोध्छु तपाईलाई सोधिरहेको पृच्छामि अहं पृच्छामि अहं पृच्छामि। धन्यवाद अनम्यूट कृत्वा पश्यतु। उमेश दिताल वदतु उमेश दिताल सः सः क्रीडति तस्य किं भवति सः क्रीडति तस्य किं भवति उमेश दिताल अनम्यूट कृत्वा वदतु। उमेश दिताल अनम्यूट कृत्वा वदतु कृपया। आम् तर्हि अन्य दिनेश आर्य क्रीडति बालकः क्रीडति। अहम् इत्यस्य किं भवति क्रीडामि शोभनम् अतीव शोभनम्।
क्रीडामि अत्यन्तम शोभनम। अब अर्कोतिर जाउँ, आमः। आमः यसको बहुवचनमा आमः हुन्छ। सुन्नु होला हजुरहरू, ध्यान दिएर सुन्नु होला, जसले भन्नुभएको छ एकचोटि भन्दा चाहिँ हात नउठाउनु होला कृपया। अपरं हस्तमुत्थापयति दिनेश अर्याल। दिनेश अर्याल वदतु वदति इत्यस्य वदति इत्यस्य अहम् इत्यस्य वदति वदामि भवति। अहम् इत्यस्य वदामि भवति। वयम् इत्यत्र किं भवति? अहं वदामि, वयम् आमि आमः। आमि आमः इति उक्तं मया। आवाज कटिरहेछ गुरुजी। ततः परं रोशन सिलवाल इतः परं। रोशन सिलवाल वदतु। हजुर नमो नमः गुरु। वदतु वदतु। वदामः अतीव शोभनम्। अहं वदामि, अहं संस्कृतं वदामि, वयं संस्कृतं वदामः। अतीव शोभनम्। अहं संस्कृतं वदामि, वयं संस्कृतं वदामः। अपरः हरिप्रसाद पाण्डे वदतु। अहं हसामि इत्यस्य किं भवति बहुवचने? वयम् इत्यत्र किं भवति? अहं हसामि, वयं। नमो नमः गुरु। नमो नमः वदतु। वयम् इत्यत्र किं भवति? वयं हसामः। अतीव शोभनम्। हसामः, हसामः। अलिकति लचिलो उच्चारण पनि गर्नुपर्छ है संस्कृतमा। हसामः मात्रै भन्नु भन्दाखेरि हसामः भन्न, सामः आमः। अतीव शोभनम्। अपरः चोपल पौडेल अस्ति, सः वदतु पृच्छामि इत्यस्य बहुवचने किं भवति? अहं पृच्छामि, वयं। नमो नमः गुरु। वयं पृच्छामः। पृच्छामः त मैले देखाइ नै सके। नृत्यामि इत्यस्य किं भवति? नृत्यामि इत्यस्य वयं नृत्यामः। अपरः वदतु। नृत्यामः अतीव शोभनम्। वयं नृत्यामः। छिटो थिचिएछ क्या, चिट चोरी हाल्नु भयो। अपरः वदतु कश्चन। अपरः कः अस्ति? सः वदतु। रमेश लामिछाने। रमेश लामिछाने कृपया वदतु। अहं किं करोमि? अहं पश्यामि, वयं पश्यामः। अतीव शोभनम्। पश्यामः, वयं पश्यामः। अहं युद्ध्यामि, युद्ध गर्छु भनेको है यो चाहिँ। युद्ध्यामि इति किं? युद्ध गर्छु। वदतु अपरः कश्चन वदतु। यः हस्तमुत्थापितवान् सः वदतु। राजेन्द्र प्रसाद भट्टराई। युद्ध्यामि, अहं युद्ध्यामि इत्यस्य बहुवचने किं भवति? वयं युध्यामः। युध्यामः, वयं युध्यामः। अहं सिञ्चामि, अहं सिञ्चामि इत्यस्य किं भवति? भवान् वदतु। अहं सिञ्चामः। वयं सिञ्चामः। वयम् इति वन, वयं सिञ्चामः इति भवति। वयं सिञ्चामः। सम्यक् शृणोतु कृपया, राम्रोसँग सुन्नु होला कृपया, सम्यक् शृणोतु। अतीव शोभनम्। उपस्थितये धन्यवादाः। अन्येषामपि बारः समागच्छति। अर्कोको अनि बार आउँछ। अब चाहिँ म हजुरलाई अभ्यास गराउँदैछु है। अभ्यास गराउँदा म के गर्छु भने, म जसले हात उठाउँछ उहाँलाई अब फरक तरिकाले अभ्यास गराउँछु। बसति भन्छु म, हजुरहरूले बसामि बसामः भन्नुपर्छ यसरी। बसति, बालकः बसति, अहं बसामि, वयं बसामः। युवती उत्तिष्ठति, अहं उत्तिष्ठामि, वयं उत्तिष्ठामः। यसरी भन्नुपर्छ है। बसति भनेपछि बसामि बसामः भन्नुपर्छ हजुरहरूले। यो चाहिँ हजुरहरूको रचनात्मक अभ्यास हो। यसमा थोरै तपाईहरुले बनाउन पनि सिक्दै हुनुहुन्छ। रचनात्मक अभ्यास हो। बसति मात्रै भन्छु म, भवन्तः किं वदन्तु? बसामि बसामः भन्नुहुन्छ। अहं बसामि, वयं बसामः भनिदिनु भयो भने त्यो भन्दा राम्रो हुन्छ। हस्तमुत्थापय के हस्तमुत्थापयन्ति? मधुजित पाण्डे। मधु अजित पाण्डे कृपया वदतु। बसति, बसति, अहं, बालकः बसति, अहं बसामि, वयं, अहं बसामि, वयं बसामः। अतीव शोभनम्। वयं बसामः। एकपल्ट पालो आइसकेको हात उठाइदिनु होला है। उत्तिष्ठति, सञ्जय तिमसिना। उत्तिष्ठामि, उत्तिष्ठामः। अतीव शोभनम्, धन्यवादः। अपरः मज्जति, मज्जामि, मज्जामः।
धन्यवाद अनम्युट कृत्वा वदतु एकचोटि बोलेपछि अनम्युट गरेर बस्नु होला अर्कोको पालोलाई नेक्स्टलाई छोड्दिहाल्नु होला है देवराज तिवारी अपरः वदतु प्रणमति देवराज तिवारी वदतु प्रणमति प्रणमति देवराज तिवारी अहं प्रणमामि वयं प्रणमामः अतीव शोभनम् अपरः वदतु लिखति मानसी पहाड़ी अहम लिखामि वयम लिखामः अतीव शोभनम् धन्यवादः अपरः माता पचति अपरः वदतु देवराज तिवारी देवराज तिवारी उक्तवान् अपरः वदतु अहं पचामि वयं पचामः अतीव शोभनम् कः उक्तवान् अपरः वदतु नमस्करोति संप्रेषण बस्याल नमस्करोति नमस्करोमि नमस्करोम म्यूटा जाता गुरव पर्वतराज गुरु अनम्यूटम करोतु मैले मिलाएँ म्युट भएको रहेछ क्षम्यता यो करोतिको चाहिँ करोमि त हुन्छ तर करोमह चाहिँ हुँदैन कुर्मह हुन्छ है यसमा चाहिँ अलिकति थोरै सूत्र मिल्दैन माथिको त्यही भएको हुनाले यसको फरक व्याकरण भएको हुनाले कतिपय त्यस्तो अपवादहरू पनि छन् त्यसलाई ख्याल गर्नुपर्छ करोति करोमि कुर्मः हुन्छ कुर्मः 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 इति नमस्कुर्मः इति भवति किं भवति नमस्कुर्मः बालकः जानातु भवान् जान्नु होला ख्याल गर्नु होला नमस्कुर्मः भवति अपरः क हस्तम् उत्थापितवान् मानसी पहारी लोअर ह्यान्ड करोतु अहं कृतवान् अपरः पूजा नेपाल वदतु फुल्लति अहम फुल्लामि वयम फुल्लामः अतीव शोभनम् गौः चरति अपरः वदतु गणेश पौडेल वदतु तत्र सञ्जाले काशीराज पाण्डे अपरः वदतु डॉक्टर गुरुदेव गणेश पौडेल वदतु भवान् चरति गौः चरति अहं गौ चरामि वयं गौ चरामः अहम गौ चरामी हुँदैन चारयामी हुन्छ तर त्यो पनि अलि फरक छ म चर्छु भन्नुस् न सिधै अहिले तत्कालका लागि अभ्यास गर्नु न छ अहिले घाँसै खाइहाल्नु पर्ने छैन यसका लागि धन्यवाद राम्रो गर्नुभयो तर अहिले चाहिँ के गर्नु छ भने अहम चरामी भनिदिनुस् न अभ्यासका लागि हो केही फरक पर्दैन अहम चरामी वयम चराम चर्नुको अर्थ यहाँनेरि घाँस खानु मात्रै हुँदैन चर्नुको अर्थ हिँड्नु भन्ने अर्थ नि हुन्छ चर्नुको अर्थ यसो टहल टुक्रा गर्नु भन्ने नै हुन्छ त्यही भएर चरामी भन्दा फरक पर्दैन धन्यवाद हजुरले राम्रो भन्नुभयो तर बीचमा अहम गौः चरामी चाहिँ हुँदैन अहम गौ चारयामी त्यस्तो हुन्छ ठिक छ अतीव धन्यवाद अपरः अभ्यासः अभ्यासं कुर्मः अभ्यासमेव वयं कुर्मः पश्यति इत्यस्य किं भवति अपरः वदतु पश्यति विष्णु नेपाल वदतु भानु नेपाल भवान् वदतु अहं पश्यामि वयं पश्यामः अतीव शोभनं धन्यवादः अपरः वदतु महिला लिम्पति समीर अधिकारी वदतु अहं लिम्पामि वयं लिम्पामः अतीव शोभनं धन्यवादः अपरः कः अस्ति अजय रिसाल वदतु बालकः गृहं प्रविशति सः प्रविशति वदतु भवान् अहं प्रविशामि वयं प्रविशामः
अहं वयं प्रविशामि प्रविशामः अतीव शोभनम् अपरः कः अस्ति जनकराज पोखरेल डॉक्टर काशीराज पाण्डे इति अपि अस्ति उमेश धिताल इति भवद्भिः प्रथममेव उक्तं भवान् कृपया लोअर हैंड करोतु अपरः अस्ति डॉक्टर काशीराज वदतु अहं गायामि सः गायति तस्य वदतु भवान् अहं गायामि वयं गायामः अतीव शोभनम् अपरः कः अस्ति हरिकृष्ण लामिछाने अस्ति हरिकृष्ण लामिछाने वदतु युवती आरोहति वदतु जीवन पौडेल वदतु जीवन पौडेल तो भवान् अस्ति एव कः अस्ति अपरः संसित ग्रीष्म गुरागाई अस्ति संसित ग्रीष्म गुरागाई वदतु संसित ग्रीष्म युवती आरोहति अनम्यूट कृत्वा वदतु अहम् आरोहामि वयम् आरोहामः अतीव उच्चारणं शोभनं भवतां धन्यवादः कति राम्रो उच्चारण छ हजुरको धन्यवादः अपरः अस्ति का जनक हरिकृष्ण लामिछाने अस्ति हरिकृष्ण लामिछाने वदतु हरिकृष्ण लामिछाने क्षालयति सः क्षालयति अहं क्षालयामि वयं क्षालयामः अतीव शोभनं धन्यवादः उच्चारणे किञ्चित् विचारः करणीय उच्चारणमा अलि ध्यान दिनु होला नलजाइकन बोल्ने गर्नु होला अरु बेला पनि अतीव धन्यवाद अपरः अस्ति खादति विजय कुमार झा अहं खादामि वयं खादामः अतीव शोभनं प्रैतोष लामिछाने वदतु बालकः अस्ति एषः प्रैतोष लामिछाने उपदिशति इत्यस्य वदतु उपदिशामि इति वदतु उपदिशामि किं वदतु उच्चारयतु उपदिशामि रानी झा वदतु विचारयति इत्यस्य वदतु रानी झा अनम्यूट कृत्वा वदतु रानी झा अहं विचारयामि वयं विचारयामः अहं विचारयामि किम् अहं विचारयामि वयं विचारयामः अतीव शोभनम् इतः परम् अभ्यासः अस्ति अभ्यासे किं कुर्मः अभ्यास तपाईहरुले यो स्क्रिन शेयर गरेर स्क्रिनशट गरेर राख्नु होला र त्यसका लागि चाहिँ तत्र उपयुक्तानि क्रियापदानि स्थापयन्तु रिक्तस्थानेषु उपयुक्तानि क्रियापदानि स्थापयन्तु उपयुक्त क्रियापदहरू राख्नु होला अब 2 मिनेटमा म कक्षा समाप्त गर्छु यो चाहिँ तपाईहरुको लागि छुट्टै अभ्यास हो मैले अभ्यास गराएँ हजुरहरुले भन्नुभयो राम्रो गर्नुभयो क्रियापदहरू यो चाहिँ तपाईहरुको भोकाबुलरीको लागि हो तपाईहरुलाई अभ्यास गर्नको लागि हो यो क्रियापदहरू छन् यसमा र अहमको लागि छ यहाँ इच्छामि गच्छामि खादामि मात्रै छ यो हेर्नु होला र यसलाई स्क्रिनशट गर्नु होला 1 भनेछु एकम 2 त्रीणि चत्वारि पञ्च क्षणेषु कुर्वन्तु एकवचनं बहुवचनं च अस्ति अत्र क्रियापदानां तेषाम् एव क्रियापदानाम् एकवचनं बहुवचनं च अस्ति स्क्रीनशॉट कुर्वन्तु तत्र ग्रहणं कुर्वन्तु एकं 2 त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश क्षणेषु कुर्वन्तु संस्कृतगीतं गायामः एकः कश्चन सः वदतु अपरे अपि वदन्तु भित्रै बोल्नु होला है हजुरहरुले 1 मिनेट समय लिन्छु म हजुरहरुको सुरस सुबोधा विश्वमनोज्ञा सुरस सुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा
अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कवि कोकिल वाल्मीकि विरचिता कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा रामायण रमणीय कथा अतीव सरला मधुर मंजुला अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना सहैव वदन्तु सर्वे व्यास विरचिता गणेश लिखिता व्यास विरचिता गणेश लिखिता महाभारत पुण्य कथा महाभारत पुण्य कथा कौरव पांडव संगर मथिता कौरव पांडव संगर मथिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। अतीव धन्यवाद जीवन गुरुलाई धन्यवाद उहाँले साथ दिनुभयो सँगै सबैले पढ्नुभयो धन्यवाद छ। अस्तु अस्तु विरमामः भनेको छुट्छौं रोकिन्छौं आजलाई पुनर्मिलामः फेरि भेट्छौं विरमामः अस्तु अद्य विरमामः पुनर्मिलामः जयतु संस्कृतं सर्वे सहैव वदन्तु जयतु संस्कृतं नमो नमः धन्यवाद अहिलेसम्म साथ दिनुभयो सबैलाई धन्यवाद छ। लिंक आएको होला हाजिरीको कृपया उपस्थितिं जनयन्तु तत्र तत् सर्वे अपि कुर्वन्तु एकवारम् एव कुर्वन्तु अद्य भवन्तः अंकानि अपि प्राप्नुवन्ति नमो नमः। हरि ओम। ओम मनोज महाभागः मम ध्वनि श्रूयते आम् आम् श्रूयते अस्तु धन्यवादः। अतीव मनोहारि प्रशिक्षणं प्रदत्तं आचार्य पर्वतराज घिमिरे महोदयेन। इतः परम् अहम् अविलम्बेन अस्य कार्यक्रमस्य समीक्षक महोदयान् विद्यावारिध्युपाधि सहितान् गुरुप्रसाद सुवेदी महाभागान् अनुरुणद्मि। ते अद्यतनस्य कार्यक्रमस्य समीक्षणं कुर्वन्ति। ततः परं प्रमुखातिथि महोदयाः स्वस्य मन्तव्यं प्रस्तुवन्ति। अधुना अहं विरमामि। ओम तद्दिव्यमव्ययं धाम सारस्वतमुपास्महे यत् प्रकाशात् प्रलीयन्ते मोहान्धतमसश्चटाः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः सभाभ्यः सभापतिभ्यश्च संस्कृत संभाषण द्वारा स्वसंस्कारस्य स्वसंस्कृतेश्च रक्षात्मके अस्मिन् कार्यक्रमे भवन्तः सर्वे अपि समुपस्थिताः सन्ति इति भवन्तः धन्यवादार्हाः। अद्यतन प्रशिक्षण कार्यक्रमे सभापतिरूपेण उपस्थितः जनकपुर उपमहानगरपालिकाया प्रमुखः एवं प्रमुखातिथि आचार्यवर्यः स्वामी जगन्नाथ महोदयः एवं अन्ये प्रशिक्षकाः प्रशिक्षार्थिनश्च हर्षप्रकर्ष विषयः अत्यन्तं हर्षस्य विषयः भवन्तः संस्कृत प्रचाराभियाने संलग्नाः सन्ति। अहम् अद्य
कार्यक्रमस्य अद्यतन कार्यक्रमस्य समीक्षकः। अतः स्वल्पैव चोभि थोरै शब्द द्वारा अद्यतन कार्यक्रमस्य किंचित समीक्षणं करोमि। प्रशिक्षणं श्रुत्वा नगाधिराजस्य प्रशिक्षणं दृष्ट्वा प्रशिक्षण कौशलं दृष्ट्वा अहम् अतीव हर्षान्वितः अस्मि। एतस्य संस्कृत भाषा प्रयोगे नैपुण्यम अस्ति। नैपुण्यम मनेको निपुणता, सिपालुपन, नैपुण्यम अस्ति। एवं च स्मितपूर्वाभिभाषी, मुस्कान सहित बोलने, स्मितपूर्वाभिभाषी वर्तते। एवं तस्य मनसि कृतज्ञताया भावना अपि अस्ति। शब्द प्रयोगे संकोचः नास्ति। भाषायाम् अधिकारः अस्ति। अतः एषः कुशलः प्रशिक्षकः। प्रशिक्षण कौशलं तु अस्ति एव, सहैव प्रविधि प्रयोगस्य कौशलम् अपि अस्ति। प्रविधि इत्युक्ते कंप्यूटर इत्यादीनां प्रयोगस्य कौशलम् अपि अस्ति। अतः कार्यक्रमे सौन्दर्यं, कार्यक्रमे आकर्षकता, कार्यक्रमे आकर्षणम् अस्ति। अतः अद्यतन कार्यक्रमस्य विषये प्रशंसायाः शब्दात् अन्यत् किमपि नास्ति। तथापि विषयद्वयम् अहम् उपस्थापयामि। एकः विषयः अस्ति सहभागिनः प्रशिक्षकेन उच्चारितस्य शब्दस्य उच्चारणं कुर्वन्तु, तदर्थम् अवसरः देयः भवति। यथा अहं छात्रः अस्मि, उच्चारयतु अहं छात्रः अस्मि इति समयः प्रशिक्षार्थिनां कृते आवश्यकः भवेत् इति अहं मन्ये। एतदर्थम् इतोपि किंचित शनैः शनैः स्यात्, मध्ये मध्ये उच्चारणस्य अवसरः स्यात्। एवं च भवान् उच्चारयतु इति कृत्वा, इति उक्त्वा, यथा संगणकं यदि अस्ति चेत्, कंप्यूटर यदि अगाडि छ भने तेषां मुखाकृतिं वयं पश्यामः। ते संकेतद्वारा अपि उच्चारणं कुर्वन्तः सन्ति न वा इति विचारयामः। एतदर्थम् उच्चारणस्य अवसरः देयः, अन्यथा श्रवणमात्रेण कर्णयोः पवित्रता भवेत् न वा इति किंचित् मया अनुभूतम्। एतदर्थं शनैः शनैः एकः नियमः अस्ति, अभ्यासार्थे द्रुतां वृत्तिं प्रयोगार्थे तु मध्यमां, शिष्याणाम् उपदेशार्थे कुर्याद् वृत्तिं विलम्बिताम् इति। विलम्बिता वृत्ति अवलम्बनीया वा इति मम प्रस्तावः। एवं च अन्यः एकः विषयः अस्ति, इतोपि सरल शब्दानां प्रयोगः यदि भवेत् तर्हि इतोपि शोभनं स्यात्। एतदर्थम् अद्य सरलतमः शब्दाः एव प्रयुक्ताः सन्ति, तत्र चिन्ता नास्ति। तत्रापि अहं विशेषतः यत् विचारयामि तद् वदामि। यथा हस्ति शब्दस्य प्रयोगः अस्ति। हस्ति शब्दस्य प्रयोग विषये यदि सहभागिनः रूपावलिं न जानन्ति तर्हि तदर्थं हस्ति, हस्तिनौ, हस्तिनः इति तु कठिनं भवति। अनि हस्तिनः इति उच्चारणे तु अभ्यासः नास्ति। हस्तिस्य इति तु न वक्तव्यम्, अशुद्धं भवति। एतदर्थं गज शब्दस्य प्रयोगः भवेत्, तत्र सरलताया प्रयासः। एवं च यथा राजा इति अस्ति, अत्र तु तथा प्रयोगः न दृष्टः। राजा इति, राजा षष्ठी किं भवति, राजास्य न भवति, किं वक्तव्यं, चिन्ता भवति। एतदर्थं प्रयोक्तुः कौशलं। प्रयोक्ता यदि राजा शब्दस्य अग्रे महा इति योजयति तर्हि स महाराजः भवति। अनन्तरं महाराजस्य इति प्रयोगे सरलता भवति। यदि वयम् अभ्यासं न कारितवन्तः तर्हि खादति इति अनेन कार्यं चलति। एतदर्थम् अत्ति इत्यस्य प्रयोगे जनाः सम्यक् न स्मरन्ति वा। छिनत्ति, छेदनं करोति इति तु अस्ति एव। छिनत्ति इति
एतस्य प्रयोगस्य तथा अभ्यासः न भवति वा इति चिन्ता अस्ति। अतः केचन निर्धारणीयाः, केचन शब्दाः धातवः निर्धारणीयाः, यथा आत्मनेपदी शब्दानामपि केषाञ्चन अत्यन्तम् आवश्यकता भवति, यथा लभते इत्यादि, तेषां प्रयोगः भवतु, परन्तु येषां विना अपि कार्यं चलति तेषां प्रयोगः मास्तु इति विचारणीयं वा इति मम प्रस्तावः अस्ति। तथापि अद्य यथा मया दृष्टं, यथा पूर्वमपि श्रुतमासीत्, संस्कृतमयः नेपालः इत्यत्र एतस्य प्रभावः प्रचारः सर्वत्र आसीत्। तत्र कथङ्कारम् एषः अध्यापयति इति कदाचित् कदाचित् मया अपि श्रुतं। तत्रापि जनानां मनसि प्रभाव उत्साह उत्सुकता आसीत्। अद्यापि उत्सुकता उत्साहः सम्यक् दृष्टः। एतदर्थं यदि प्रशिक्षार्थिनः उत्साहिनः सन्ति तर्हि तु प्रशिक्षकस्य कौशलं प्रशंसनीयमेव, एतस्य कौशलं प्रशंसनीयमेव इति अहं मन्ये। अतः भूरि भूरि प्रशंसा परैः शब्दैः एतं सभाजयामि। एवञ्च अन्यत् किमपि किञ्चित् वक्तव्यमस्ति समीक्षणात् अतिरिक्तमपि। संस्कृतस्य प्रचारं वयं किमर्थं कुर्मः, संस्कृतस्य प्रभावः किमर्थं भवेत् इति विचारयामः। संस्कृतम् अस्माकं संस्कारस्य, संस्कृतेः एकताया भाषा अस्ति। वयं नेपालदेशस्य जनाः, नेपालिनः, नेपालाभिजनाः। नेपालस्य पश्चिमक्षेत्रे महाकाली स्थाने, पूर्वक्षेत्रे मेची स्थाने, दक्षिणतः एवं उत्तरतः सर्वेषामपि समवायः नेपालदेशः। वयं भिन्न भिन्न भाषाः वदामः, भिन्नां भिन्नां संस्कृतिं वा अथवा परम्परां वा पालयामः। तथापि अस्माकं मनसि या भावना अस्ति, एकताया भावना, तस्या पुनर्जागरणम् आवश्यकम्। नो चेत् इदानीन्तन राजनीतिद्वारा यदि वर्गस्य, समाजस्य, जातेः, समुदायस्य भाषाया वा विभागः भवेत् तर्हि वयं सर्वे नेपालिनः इति न भवामः। यथा एका अङ्गुली पृथक् अस्ति, अन्या अङ्गुली पृथक् अस्ति, अन्या पृथक् अस्ति, सर्वेषां समवायः भवति तर्हि मुष्टिः भवति, एतस्य प्रहारः महान् भवति, परन्तु अङ्गुल्याः प्रहारः किमपि न भवति। एतदर्थम् अस्माकं एकताया आवश्यकता अस्ति। एकता नाम राजनीतिमात्रेण तु न भवति, अस्माकं मनसि स्थिता या भावना अस्ति। यथा वयं सर्वे अपि पर्वतीयाः, हिमालयस्थाः अपि जानकी वन्दनां कुर्मः, जानकीं प्रति अस्माकं सर्वेषां पर्वतीयानां, हिमालयस्थानाम् अपि श्रद्धा भवति। यथा मुक्तिनाथ प्रदेशे भगवान् मुक्तिनाथः अस्ति, तत्र भवतां सर्वेषां भारतीयानां, अन्येषां वैदेशिकानाम् अपि श्रद्धा अस्ति। नेपाल देशस्य या सार्वभौम संस्कृतिः अस्ति, तया संस्कृत्या एव अस्माकं एकताया संरक्षणं भवति। सा एकता, सा संस्कृति कुत्र प्रतिष्ठिता अस्ति? संस्कृते प्रतिष्ठिता अस्ति। संस्कृतिः संस्कृताश्रिता। एतदर्थं नेपालदेशः भवेत्, हिन्दुराष्ट्रं भवेत्, अस्माकं पशुपतिनाथः राष्ट्ररक्षकः भवेत्, अस्माकं आदर्श जननी जानकी सर्वेषाम् आदर्शभूता भवेत्, अस्माकं मुक्तिनाथ मंदिरं सर्वेषां श्रद्धा केन्द्रं भवेत्, एवं बुद्धः सर्वेषाम् आदरणीयः भवेत्, पाथिभरा देवी सर्वेषां वन्दनीया भवेत्। एतदर्थम् अस्माकं समवायः, संघटनम्, एकता आवश्यकी। एतदर्थं संस्कृति आवश्यकी, तदर्थं संस्कृतम् आवश्यकम्। संस्कृति संस्कृताश्रिता। अतः अद्य अहं ज्ञातवान् उपमहानगरप्रमुखः अत्र उपस्थितः अस्ति। नेपाल सर्वकार द्वारा जयतु संस्कृतम् इति संस्थायाः आग्रहेण अथवा प्रयासेन एवं च अन्येषामपि प्रयासेन सर्वेषु विद्यालयेषु अपि अनिवार्य रूपेण अथवा इदानीम् इच्छाधीन रूपेण संस्कृतस्य पाठ्यक्रमाः तत्र आयोजिताः सन्ति अथवा निर्मिताः सन्ति। सर्वेषु विद्यालयेषु अथवा यावत् शक्यते विद्यालयेषु संस्कृतम् अनिवार्यं भवेत्।
यदि संस्कृतम् अनिवार्यं भवति तर्हि भवताम् अस्माकं सर्वेषामपि संस्कारस्य रक्षा भवति। संस्कारस्य रक्षा नाम अस्माकं रक्षा। एतदर्थम् अद्य उपमहानगर प्रमुखः अत्र उपस्थितः अस्ति। यावत् शक्यते केवलं जनकपुरस्य एव न, सर्वेषामपि पालिका प्रभृतीनां पालिका पदवाच्यानां प्रमुखाः ये शृण्वन्ति, प्रतिनिधयः ये शृण्वन्ति, स्वकीय प्रभाव क्षेत्रे स्वकीय क्षेत्रे विद्यालयेषु संस्कृतस्य पाठ्यक्रमस्य प्रयोगः भवेत् एवं संस्कृतस्य रक्षा भवेत्। यतोहि इदानीं जनाः इव न सन्ति, जनाः अपि कदाचित् दानवाः इव जायन्ते, रक्षकाः अपि कदाचित् भक्षकाः भवन्ति। तेषां दोषः नास्ति, तेषां संस्कारस्य दोषः। सः संस्कारः संस्कृतेन संस्कृतः संस्कारः करणीयः। विकृतः संस्कारः तु संस्कारः न भवति, विकारः भवति। मनसि विकारः भवति, मुखे विकारः आगच्छति, स्वभावे अपि विकारः आगच्छति। विकारः न भवतु, विकारस्य अपाकरणाय संस्कारः आवश्यकः। तदर्थं शिक्षा आवश्यकी, संस्कृता शिक्षा भवेत्। एतदर्थं संस्कृत शिक्षायाः प्रचारः सर्वत्र भवतु। इदानीं सर्वत्र विश्वस्मिन् विश्वे यथा ह्यस्तन कार्यक्रमः 10,000 जनैः सहर्षं सोत्साहं दृष्टः, अद्यतन कार्यक्रमः अपि मन्ये 10,000 जनैः अवलोकितः इति हर्षस्य विषयः। अस्माकं संस्कृतस्य ज्ञानं दृष्ट्वा अन्ये वैदेशिकाः अपि प्रभाविताः सन्ति। वयं स्वकीयं धनं किमर्थं त्यजामः? अस्माकं धनम् अस्ति संस्कृतम्, अस्माकं ज्ञान वैभवम् अस्ति संस्कृतम्। अस्माकं गीता अत्र दमौली स्थाने तनहु जनपदे लिखिता। अस्माकं रामायणम् अत्र वाल्मीकि मुनिना त्रिवेणी स्थान स्थितेन वाल्मीकि मुनिना लिखितं वाल्मीकि रामायणम्। एवं च जनक दर्शनं यद् वर्तते तत्तु शंकराचार्य प्रतिपादित वेदांत दर्शनात् अपि अत्यन्तम् उपकारी, अत्यन्तं व्यावहारिकं दर्शनं वर्तते। अतः जनक दर्शनस्य प्रचारः यदि भवेत्, जनक नाम्ना केवलं जनकपुरस्य एव न, समग्र नेपाल देशस्य एव वैभवं सुरक्षितं भवेत्। परन्तु जनकं संस्कृतं विहाय अन्यः कोऽपि न जानाति। आंग्ल भाषां यः पठति स संस्कृतं न, स जनकं न जानाति। जनकस्य ज्ञानाय, जनकस्य प्रचाराय, सीतायाः प्रचाराय एवं बुद्धस्य प्रचाराय एवं अस्माकं एकतायाः संरक्षणाय अपि संस्कृतम् आवश्यकम्। इदानीं 15 दिनैः तु केवलं वातावरण निर्माणं कृतम्। एतेन वातावरणेन संस्कृतं प्रति उत्साहः भवति, परन्तु एतस्य कार्यान्वयनं तु भवद्भिः करणीयम्, अस्माभिः करणीयम्। एतद् उक्त्वा अत्र समुपस्थितान् सर्वान् अपि भूयो भूयः नमामि। अन्ते च भवन्तः सर्वे अपि संस्कृतं पठन्तु। मुखे मुखे संस्कृत गर्जनं स्यात्, गृहे गृहे संस्कृत गर्जनं स्यात्, मुखे मुखे संस्कृत नर्तनं स्यात्। बालोऽपि ब्रूयात्, तरुणोऽपि ब्रूयात्, वृद्धोऽपि ब्रूयात् खलु विश्वभाषाम्। जयतु संस्कृतं, जयतु जानकी माता, जयतु जनकः राजर्षि। धन्यवादाः। धन्यवादाः प्रदीयन्ते आचार्येभ्यः गुरुप्रसाद सुवेदी महोदयेभ्यः। एते महेश संस्कृत गुरुकुलस्य प्राचार्याः सन्ति। इतः परं कार्यक्रमस्य प्रमुखातिथ्यं एते निर्वहन्तः सन्ति स्वामिनः जगन्नाथाचार्य महोदयाः लक्ष्मीनारायण मन्दिरस्य भरतपुरनगरस्थस्य एते पीठाधीशाः सन्ति। तत्र च गुरुकुलस्य सञ्चालनं कुर्वन्ति। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य नेपाली विभागे अध्यक्षचराः एते सन्ति स्वामिनः जगन्नाथाचार्य महोदयाः। एते स्वमन्तव्यस्थापनाय मया अनुरुध्यन्ते। इतः परं स्वामीवर्याणां क्रमः। कुन नामबाट आउनु भएको छ? कति कालः अस्माभिः प्राप्तः तत् ज्ञात्वा वक्तुं शक्यते। पृच्छते 5 निमेषादधिकं 10 निमेषान् न्यूनम्। वृद्धं किल यानं नारभ्यते आरम्भणानन्तरं न विरमति।
आम् आम् आचार्याः आचार्यः 5 निमेषाधिकं 10 निमेषान् न्यूनम् 10 निमेषपर्यन्तम् अन्ततः जानामि आरभ्य आम् आम् वन्दामहे महीयां समं सलं विजटाधरं यत् कङ्कणकुणत्कार रूपं शब्दानुशासनं ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवं उपास्महे। नमो वाचे संस्कृतायै। सर्वे वदन्तु नमो वाचे संस्कृतायै। नमो वाचे संस्कृतायै। वयम् इदानीमपि अत्र देशे विश्वस्मिन् वा रोगाक्रान्त वेलायाम् अस्याम् अपि सर्वरोग शारीरिक मानसिक सर्वरोग निदानभूतं संस्कृतम् अस्माभिः सेव्यते सेव्यमानमस्ति इति अत्यन्तं प्रमोदोत्कर्षम् अनुभवामहे। एकः श्लोकः इदानीं भवतां कार्यक्रमं दृष्ट्वा अस्माकं कार्यक्रमं संस्कृत नायकं संस्कृत शिक्षकं कार्यक्रमं दृष्ट्वा सन्नेन मया एकः श्लोकः इदानीमेव रचितः। लिखितो नास्ति रचित एव इदानीं श्रावयामि। सर्वदेश दशाकालेषु अव्याहत पराक्रमा वाणी संस्कृतैसा सर्वलोकहितैषिणी इति सर्वैः विचारणीयमस्ति। यथा सर्वलोकहितैषिणी अस्ति संस्कृतवाणी सर्वलोकहितैषिणी अस्ति। लोकशब्दो अर्थद्वयम् अभिधत्ते वदति। लोकस्तु भुवने जने इति कोशः। सर्वलोकहितैषिणी इत्यस्य सर्वेषां जनानां सर्वदेशस्थानां सर्वविधानां प्राणिनां विशेषतः सर्वेषां मनुष्याणां हिताय एषा भवति। सर्वेषां लोकानां सर्वदेशानां हिताय अपि भवति। एषा सर्वेषु देशेषु सर्वासु दशासु सर्वेषु कालेषु एषा नित्या इत्युच्यते। शाश्वत भाषा नित्य भाषा इत्युच्यते। वेदमयी भाषा इत्युच्यते। इदम् अद्यापि काले अत्यन्तं घोरे कलियुगेपि संस्कृतम् यदि सर्वैः सम्भूय एवं प्रकारेण सेव्यते चेत् अस्याः भाषायाः नित्यता अस्माभिः प्रमाणीक्रियते। तस्मात् भवन्तः सर्वेपि ये अत्र आगताः आगमिष्यन्ति 15 दिनेषु एते सर्वे अस्माभिः धन्यवादैः पुरस्क्रियन्ते, धन्यवादैः आद्रियन्ते। न तावदेव अस्माभिः प्रणामसतैः सर्वे संस्तूयन्ते भवन्तः। गुरुप्रसाद महोदय अत्र वर्तन्ते। काश्यामपि तेषां महान् प्रभावः आसीत् अस्माकं तत्र अध्यापकत्वकाले येषां छात्रत्वकाले अस्माभिः अनुभूतं दृष्टं। तत्र कारणतापि कथञ्चित् निर्व्यूढा। तथैव अन्येपि घिमिरे महोदय पर्वतराजः अद्य प्रशिक्षकः संभवतः स एव आसीत् इति मया अनुभूतः। नगाधिराज इति गुरुप्रसादे सा उक्तः। तस्य प्रवचनम् अथवा पाठनशैली सा उत्तमा अनुभूता, सरला च अनुभूता। संस्कृतं शुद्धम् एव अस्ति इति विचारयामि। तत्रापि परिष्कारः पुनः पुनः कर्तव्यो भवति। वाणी सर्वदा सेव्या भवति। स कर्म न 15 दिनैः परिपूरितो भवेत्। तदा समाप्तिः न स्यात्। अस्य आरम्भकालः 15 दिनात्मको भवतु। अग्रे कार्यक्रमः
वर्धयन्ताम् पञ्चदशिभिर्दिनैः कृत्वा ततः परं त्यजते चेत् पुनः सर्वेषां विस्मरणं भवति। इदानीं मिथिला प्रदेश 2 नंबर इति नेपाली भाषायां वदन्ति। 2 नंबर नहीं 1 नंबर जाता इदानीं। प्रथमायां संख्यायाम् आगता न 2 नंबर स भवति, स प्रथम नंबर इति वक्तव्यम्। यतोहि प्रथम नंबरे अपि प्रथम संख्यायामपि एषः क्रमो नास्ति, ततः परासु संख्यासु अपि नास्ति। तस्मात् अयं तु प्रथम गणनीयः परिगणनीयो जातः इति मन्ये। तत्र सः महोदयो अस्ति। राजपदे तु सः इदानीं नास्ति, परन्तु अयं संस्कृत राज्यस्य साम्राज्यस्य रक्षणाय अयं कल्पितः स्यात्। अयमपि अत्यन्तं वन्दनीयः अस्ति। सः तत्र नगरपालिकायाः प्रमुखः मेयर पदवाच्यः अस्ति इति श्रूयते। सोऽपि संस्कृतं ब्रूयात्। अहं मन्ये सोऽपि जानाति, अन्यथा जानीयात्। स वृद्धो वा स्यात् युवा वा स्यात्, मया न दृष्टः, द्रक्ष्यते अवश्यं। सोऽपि इदानीम् अध्यक्षं करोति, अवश्यं सः अपि पठिष्यति। केवलम् अध्यक्षकरणेन नालं पर्याप्तं नास्ति, सर्वैः वृद्धैरपि शिक्षितुं शक्यते। विशेषतो मिथिलो देशः राजसी धनकदेशः अत्यन्तं संस्कृतमयः धर्ममयः शास्त्रमयश्च आसीत्। व्याकरणादीनां बहूनां न्यायस्य अन्येषां विशेषतो व्याकरणशास्त्रस्य अत्यन्तं प्रबलः प्रचारः पुराकाले तत्र आसीत्। इदानीमपि किञ्चित् अस्ति। भारतभागे वा स्यात्, नेपालभागे वा स्यात्। इदानीं मिथिलाप्रदेशः द्विधा विभक्तः अस्ति। तस्मात् राजसी जनकस्तु नेपालभागे अस्ति, अन्ये विद्वांसः अन्यस्मिन् भागे भारतभागे स्युः। तस्मात् सर्वे प्रणम्याः धन्यवादाः। मदीयः कालः अद्य एतावदेव समाप्यते। सर्वेभ्यो नमांसि भूयांसि। जय श्रीमन्नारायण। ओम आचार्याः एते जगन्नाथस्वामिनः आसन्। भरतपुरमहानगरस्थस्य लक्ष्मीनारायणमन्दिरस्य तत्र आश्रमस्य विद्यालयस्यापि सञ्चालकाः एते सन्ति। सम्पूर्णानन्द संस्कृत विश्वविद्यालये ये एते प्राध्यापकचराः विभागाध्यक्षाः आसन्। अधुना इतः परम् अस्य कार्यक्रमस्य आध्यक्षं स्वीकुर्वाणाः ये सन्ति नगरप्रमुखाः लालकिशोरसाह महाभागाः। एते धनुषामण्डलस्य जनकपुरधाम क्षेत्रस्य जनकपुरधाम उपमहानगरपालिकायाः नगरप्रमुखाः सन्ति इति धनञ्जय भण्डारी गुरोः मया ज्ञातम्। अथ च एते आयोजकसंस्थायाः अपि संरक्षकाः सन्ति। जयतु संस्कृतम संस्था मा पनि उहाँ जोडिनु भएको छ। आयोजक संस्थाका पनि उहाँ संरक्षक हुनुहुन्छ भन्ने जानकारी मैले धनञ्जय गुरुजीबाट पाएको छु। अतः एते स्वमन्तव्य प्रदानेन अस्मान् सभाजयन्तु, अस्य कार्यक्रमस्य शोभां वर्धयन्तु इति अहं निवेदयामि। अथ च अस्मिन् कार्यक्रमे मया याश्च त्रुटयः विहिताः स्युः ताः सर्वाः भवद्भिः क्षन्तव्याः इति वदन् अहमपि विरमामि। विरामं याचे। इतः परं लालकिशोरसाह महाभागाः वदन्ति, ते च कार्यक्रमस्य समापनं कुर्युः इति प्रार्थये। धन्यवादः। नमो नमः। जयतु संस्कृतम्। आवाज मुक्ति भएगी? आवाज आइरहेछ, हजुरको आवाज आइरहेछ। हेलो, आवाज आइरहेछ सर, आवाज आइरहेछ। आवाज आएको छ सर, आएको छ। अयो मैले बोल्नु पर्यो? हजुर, हजुरको मन्तव्य राखेर कार्यक्रम समापन गरिदिनुस् हजुर। हजुर ए हजुर, हस् त नमस्कार। गुरु ब्रह्मा गुरु विष्णु
गुरुदेव महेश्वर गुरु साक्षात परम ब्रह्म तस्मै श्री गुरुदेव गुरुवे नमः। संस्कृत संभाषण प्रशिक्षण कार्यक्रमस्य प्रमुखातिथ्य संपूर्णानंद संस्कृत विश्वविद्यालयस्य नेपाली विभागस्य पूर्व विभागाध्यक्ष प्राध्यापकः स्वामिन जगन्नाथाचार्य महाभाग, प्रशिक्षिका, समीक्षका, आयोजक, पदाधिकारिणी, सहभागिनी, संस्कृत भाषा प्रेमी सज्जन वृंदाश्च। यो संस्कृत भाषा प्रशिक्षण कार्यक्रम मा सहभागी हुनु जनकपुर धाम उपमहानगरपालिका को हैसियतमा, किनभने जनकपुर धाम भनेको राजा जनक को राजधानी र हाल जनकपुर धाम प्रदेश नंबर 2 को राजधानी को रूप में अवस्थित हुन्। स्वाभाविक रूप में इतिहास चक्रले जहाँबाट सुरुवात हुन्छ त्यहाँ फेरि मिलन हुन्छ, दोहोरिने गर्छ। यो प्रमाणित चाहिँ अहिलेको प्रदेश नंबर 2 को राजधानी भएको हुनाले अस्थायी राजधानी नै भए पनि यो हाम्रो लागि यो कार्यक्रममा सहभागी हुनु मैले एउटा गर्वको रूपमा ठानेको छु र म यही कार्यक्रम मार्फत संस्कृत भाषा प्रशिक्षण को जुन यो सबै देश विदेश का आदरणीय हाम्रा परम आदरणीय गुरुवरहरू विद्वानहरूको सँग संवाद गर्नु पर्ने यो अवसरलाई मैले जनकपुर धाम पुनः पनि संस्कृतको केन्द्रको रूपमा स्थापित होस् भन्ने म माता जानकीसँग प्रार्थना पनि गर्न चाहन्छु र यहाँहरूको जुन प्रयास हो र जुन लगनशीलता हो, जुन प्रतिबद्धता हो, त्यसले निश्चय पनि संस्कृत भाषाको पुनरुत्थान गर्नेछ र म पनि बालकालमा संस्कृत पढाइ त्यति बेला कम्पलसरी नै थियो र पढ्ने अवसर मैले पाएको छु। पछि चाहिँ मैले मेजर विषयहरूमा चाहिँ मैले अर्को विषय लिएर पढेँ, तर संस्कृत मलाई चाहिँ एकदमै मन परेको विषयको रूपमा मैले लिएको हुँ र यहाँहरूलाई आफ्नै मुलुकमा भए पनि मुलुकभन्दा बाहिर तेस्रो मुलुकमा भए पनि जुन यहाँहरूको उत्साह र जागर को अनुभूति मैले अहिले प्रत्यक्ष रूपमा गर्ने अवसर पाएँ। यो पुरै सबै नेपालीका लागि, पुरै मिथिलावासीका लागि गर्वको विषय मैले ठानेको छु। म यहाँहरूप्रति जनकपुर धाम उपमहानगरपालिकाका सम्पूर्ण नागरिकको तर्फबाट हार्दिक आभार व्यक्त गर्न चाहन्छु र मैले मेरा आफ्ना विचारहरूमा चाहिँ मेरा आफ्ना मन्तव्यहरू राख्ने क्रममा र मैले निर्वाचनको क्रममा पनि र अझ पनि म चाहिँ शिक्षा क्षेत्रका जुन मूलभूत विकास गर्ने क्रमलाई यसो जोड्दा मैले चाहिँ विज्ञानका कुराहरू, मेडिकल कलेज, इन्जिनियरिङ कलेज अथवा अन्य विषयहरूको अथवा विश्वविद्यालयका कुराहरू गर्दा मैले चाहिँ जनकपुर धाम को जुन महत्व हो विगतदेखि अहिलेसम्मको र यो चाहिँ मतलब पहिला पनि याज्ञवल्क संस्कृत महाविद्यालय जनकपुरमै अवस्थित थियो, जसलाई त्यसो भने पछि मठ्यानीमा सारिएको हो र अझ पनि ज्ञानकूप विद्यालय हामी कहाँ छ र त्यहाँ अहिले
नेतृत्व राम्रो नेतृत्व ज्ञानकुप विद्यालयले लिएको छ र संस्कृतको सँगसँगै यो संस्कृत जो अध्यात्म र विज्ञानलाई जोड्ने काम विगतमा पनि यसले गरेको छ र अझ साक्षात रूपमा त्यहाँ संस्कृत र विज्ञानको पढाइ र अन्य विषयमा पनि एकदमै फड्को मार्ने किसिमबाट रूपान्तरण चाहिँ हुँदैछ र ज्ञानकूपमा तीनटा कूप चाहिँ मतलब सतानन्दको विद्याकूप भन्ने अझ पनि मतलब के छ भने त्यहाँ रहेको छ अवस्थित छ र यो चाहिँ जनकपुर धामलाई मैले चाहिँ एउटा जुन महसुस गरेको छु र विगतदेखि नै जनकपुर धामलाई यदि सही मायनेमा यसको विकास गर्ने हो र यसको मौलिकतालाई चाहिँ बचाउने हो यसको मौलिकतालाई पुनरुत्थान गर्ने हो जुन यसको धर्म संस्कृतिसँग जोडेको जुन यसको महत्त्व छ त्यसलाई चाहिँ मतलब यदि अगाडि सार्ने हो भने सबभन्दा चाहिँ यसको शिक्षालाई अगाडि ल्याउनु पर्छ र शिक्षालाई अगाडि ल्याउन र यो चाहिँ संस्कृत विश्वविद्यालय एउटा म चाहिँ कुरुक्षेत्रमा गएर अनुभव गरेको छु त्यहाँ एनआईटीमा मेरो छोरा पढ्दा म त्यहाँ गएको थिएँ र मैले नित्य दिन त्यहाँ म करिब 7 दिनसम्म बसेका थिएँ नित्य दिन म चाहिँ कुरुक्षेत्रको संस्कृत विश्वविद्यालयमा भरेतिर साँझतिर यसो घुम्न जान्थेँ र दिउँसो एक दिन म गएर घुमेँ त्यहाँ र दुनियाँभरिका विद्वानहरू त्यहाँ आउने गर्छन् र भारत सरकारले त्यहाँ ठुलो लगानी अझ पनि गरेको छ र त्यो एउटा रिसर्च सेन्टरको रूपमा त्यसलाई चाहिँ डेभलप गरेको छ त्यसैले जनकपुर धामलाई चाहिँ हामीले मुलुककै एउटा धरोहरको रूपमा संस्कृत विश्वविद्यालयलाई यहाँ एउटा स्थापना गर्न सकियो भने हामी चाहिँ धन्य हुन्थ्यौँ र जुन हाम्रो धार्मिक सांस्कृतिक जुन र हाम्रो सभ्यता रहिआएको छ त्यसलाई चाहिँ हामी चाहिँ मतलब जुन एउटा यसलाई उजागर गर्ने अवसरको रूपमा हामी लिन्थ्यौँ र अहिले यहाँहरूको यो संस्कृत भाषामै यो प्रशिक्षणलाई कार्यक्रमको रूपमा चाहिँ जुन एउटा 15 दिने जुन कार्ययोजनाका साथ अगाडि बढ्नु भएको छ यहाँहरूले यहाँहरूको यो पक्कै पनि यो प्रयास सराहनीय छ र योले चाहिँ मतलब के छ भने अहिलेको परिस्थितिमा यसलाई चाहिँ पौडीलाई चाहिँ मतलब के छ भने सिधा धारमा चाहिँ पौडी खेल्न जति सजिलो हुन्छ पौडी खेल्नुको अर्थ चाहिँ सही मायनेमा विपरीत दिशामा पानी बगिरहेको विपरीत दिशामा पौडी खेल्यो भने त्यसको महत्त्व जुन एउटा उसमा विश्व नै चाहिँ एउटा जुन दिशा लिएको छ त्यसलाई चाहिँ एउटा यु टर्न गर्न र मतलब सही ठाउँमा ल्याउन अहिले कोभिड-19 को भनौँ न यो उसमा चाहिँ हामी जुम मिटिङहरू गर्दैछौँ यो कोभिड-19 र कोरोनाको जुन मार परेको छ र अहिले आयुर्वेद जसरी अगाडि अग्रसर भएर आएको छ मलाई लाग्छ संस्कृतलाई यहाँहरूले जसरी संस्कृत भाषाको विकासका लागि यो अहिलेको प्रतिकूल परिस्थिति विपरीत परिस्थितिमा पनि यहाँहरूले यसलाई चाहिँ अगाडि लिएर आउन खोज्नु भएको जुन प्रयास हो यो प्रयास पक्कै पनि साहसपूर्ण प्रयास हो यहाँहरूको यो चाहिँ ठुलो योगदान छ र चाहिँ यसलाई म चाहिँ एकदमै कदर गर्छु म यहाँहरूलाई यहाँहरूको बस्तीमा म नलिउँ यहाँहरूको जुन अहिलेको मलाई चाहिँ अवसर मलाई प्राप्त गर्ने जुन जुडाइदिनु भएको छ म यहाँहरू सम्पूर्णलाई ज्ञानकुपका हाम्रा आदरणीय प्रधानाध्यापक सञ्जय झाजी लगायत यहाँहरू सबै सहभागीहरूलाई र आयोजकलाई जुन हाम्रा नेपालका विद्यालयहरू आयोजक विद्यालयहरू हुनुहुन्छ
सबैजनामा म चाहिँ जनकपुर धाम उपमहानगरपालिकाको मेयरको हैसियतले र जनकपुर धाम उपमहानगरपालिकाका सबै नगरवासीको तर्फबाट यहाँहरूलाई चाहिँ म धेरै धेरै धन्यवाद दिन चाहन्छु। यो बहुत महत्त्वपूर्ण अवसर यहाँहरूले जुटाइदिनु भएको छ। अन्तमा म संस्कृतमै यसको समापन गर्न चाहन्छु। प्रशिक्षणम विलोक्य अहम अतीतेर प्रसन्न अस्मि। अस्य कार्यक्रमस्य यथोत्तरं साफल्यं कामयनं पश्यं दिनस्य प्रशिक्षणं समापयनम् अहम अपि इतः विरमामि। नमस्कार, धन्यवाद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। जयतु संस्कृतं। जयतु संस्कृतं। धन्यवाद। जयतु संस्कृतं। जयतु संस्कृतं। शुभरात्रि। शुभरात्रि।